न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेकाषडास्या हृदि द्योतते मे मुखानि सरन्ते गिरश्चापि चित्रम् मयूराधिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् यदा सन्निधानं गता मानवामि भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरे य आस्ते तमीडे पवित्रं पराशक्तिपुत्रम् यथाब्धे स्तरङ्गा लयं यान्ति तुङ्गाः तथैवापद